श्रीवेदपुरुषाय नमः। हरिः ॐ। समिद्धो अञ्जन्क्रेदारं मातीनां घृतमग्ने मधुमत्पिन्वमानः वाजे वहन् वाजिनं जातवेदो देवानां वक्षिपर्यमा सधस्थं घृतेनाञ्जन्सम्पथो देवया नान् प्रजानन्वाज्यप्येतु देवान्न अनुत्वा सप्ते परदिशाः सजन्ताग्स्वधामसमै जजमाना यधेहि ईड्यश्चासि वन्द्यश्च वाजिन्ना शुश्चासि मेध्यश्च सप्ते अग्निश्च वा देवैर्वसुभिः सजोखाः परीतं वह्निं वहतु जातवेदाः। स्तीर्णं बर्हिः सुष्टरीमा जुखाणोरुप्रेथु परथमानं पृथिव्यां देवेभिर्जुक्तमदितिः सजोखाः स्योनं कृण्वाना सुविते दधातु। एता उवः सुभगा विश्वरूपा विपक्षोभिः श्रयमाणा उदातैः रेखवाः सतीः कवखः शुम्भमानाद्वारो देवीः सुपरायणा भवन्तु। अन्तरामितरा वरुणा चरन्ति मुखं जज्ञाना मभिसंविदाने उखासा वागुंसु हिरण्ये सुशिल्पे रेतसि यजोन विहसादयामि। प्रथमा वागुंसरथिना सुवर्णा देवौ पश्यन्तौ भुवनानि विश्वा अपि परयञ्चोदना वां मिमाना होतारा ज्योतिः परदिशा दिशन्ता आदित्यैर्न भारती वश्चो जज्ञगुं सरस्वती सह रुद्रैर्न आवीत इडोपहूता वसुभिः सजोखा जज्ञन्नो देवीरमृते खुधत्त त्वष्टावीरं देवकामं जजा न तवष्टुरर्वा जायत आशुरशवः त्वष्टेदं विश्वं भुवनं जजान बहोः कर्तारमिह जक्षिहोतः अश्वो घृतेन तमन्या समक्त उपदेवा ऋतुषः पाथ एतु वनसवदृदेवलोकं परजानन्नग्निना हव्यासवदितानि वक्षत प्रजापतेस्तपसा वा वृधानः सद्यो जातो दधिखे जज्ञमग्ने स्वाहा कृतेन हविखा पुरोगा जाहि साध्या हविरदन्तु देवाः। जदक्रन्दः प्रथमं जायमान उद्यन्त समुद्रा दूतवा पुरीखात। शेनस्य पक्षा हरिणस्य बाहु उपस्तुत्यं महि जातन्ते अर्वन्न जमेन दत्तन्तरित एनमायुनगिन्द्र एणं प्रथमो अध्यतिष्ठत। गन्धर्वो अस्य रशनामगृभणात् सूरादशवं वसवो निरतष्ट। असिजमो अस्यादित्यो अर्वन्नसितरितो गुह्येन व्रतेन असि सोमेन समया विपृक्त आहुस्ते त्रीणि दिवि बन्धनानि त्रीणि त आहुर्दिवि बन्धनान्यत्रीण्यप्सुत्रीण्यन्तः समुद्रे उतेव मे वरुणश्छान्त्सर्वण्यत्रात आहुः परमञ्जनितरं इमा ते वाजिन्नवमार्जनानीमा शफाना गुंसनितुर्निधाना अत्रा ते भद्रा रशना अपश्यमृतस्य जा अभिरक्षन्ति गोपाः। आत्मानन्ते मनसा राधजाना मवो दिवा पतयन्तं पतङ्गं मा शिरो अपश्यं पथिभिः सुगेभिरेणुभिर्जेहमानं पतत्रि अत्रा ते रूपमुत्तममपश्यं जिगीखमा णमिख आपदे गोः जदा ते मर्तो अनुभोगमानडा दिद्ग्रसिष्ठ ओखधीरजीगः अनुत्वारथो अनुमर्ज अर्वन्ननुगावोऽनुभगः कनीनां अनुव्रातासस्तव सख्यमीयुरनुदेवा ममिरे वीर्जन्ते। हिरण्यशृङ्गो यो अस्य पादा मनोजवा अवर इन्द्र आसीत। देवा इदस्य हविर्द्यमायन्य अर्वन्तं प्रथमो अध्यतिष्ठत। ईर्मान्तासः शिलिकमध्यमासः सद्गुंशूरणासो दिव्यासो अत्याः हग्गुंसा इव श्रेणिशो जतन्ते जदाक्षिखुर्दिव्यमज्ममश्वाः। तव शरीरं पतायुषवर्भन् तव चित्तं वात इव ध्रजीमान्न तव शृङ्गाणि विष्ठिता पुरुतरारण्ये घोजर्फुराणा चरन्ति। उपपरागाच्छसनं वाज्यर्वा देवद्रीचा मनसा दीध्यानः। अजः पुरो नीयते नाभिरस्यानुपश्चात् कवयो जन्तिरेभाः। उपपरागात् परमञ्जत्सधस्थमर्वा अच्छापितरं मातरं च अद्या देवाञ्जुष्टतमो हि गम्या अथा शास्ते दाशुखे वर्जाणि। समिद्धो अद्यमनुखो दुरोणे देवो देवान्यजसि जातवेदः। आतवहमितरमहश्चिकितवान्तवन्दूतः कविरसि परचेताः। तनूनपात्पथ अरेतस्य जानान्मध्वा समञ्जन्स्वदया सुजिह्व मन्मानिधिभिरुतजग्नमृन्धन् देवत्रा चक्रेणुष्यध्वरन्नः नराशगुंसस्य महिमानमेखा मुपस्तोखामजतस्य जज्ञैः जे सुक्रतवः शुचयो धियन्धाः स्वदन्ति देवा उभयानि हव्या आजुह्वान ईड्यो वन्द्यश्चायास्यग्ने वसुभिः सजोखाः त्वं देवानामसि जह्वहोता स एनान्यक्षि खितो जजीयान्न प्राचीनं बर्हिः प्रदिशा पृथिव्या वस्तोरस्य व्रज्यते अग्रे अह्नाम् विप्रथते वितरं वरीय देवेभ्य अदितये स्योनम् व्यचस्वतीर्व्या विश्रायन्तां पतिभ्य न जनयः शुम्भमानाः देवीर्द्वार बृहतीर्विश्वमिन्वा देवेभ्यो भवत सुपरायणाः आसुखवयन्ती जजते उपाके उखासा नक्ता सदतान्नियोनौ दिव्ये जोखणे बृहति सुरुक्मे अधिश्रियग्गुं शुकरपिशन्दधाने दैव्या होतारा प्रथमा सुवाचा मिमाना जज्ञं मनुखो जजध्यै प्रचोदयन्ता विदथे खुकारोपराची नञ्ज्योतिः परदिशा दिशन्ता आनो जज्ञं भारती तूयमेत्विडा मनुखवदिह चेतयन्ति तिस्रो देवीर्बर्हिरे दग्स्यो नग्गुं सरस्वती स्वपसः सदन्तु ज इमे द्यावा पृथिवी जनितरे रूपैरपिग्गुं षद्भुवनानि विश्वा तमद्यहोतरिखितो जजीयान् देवन्तवष्टा रमिह जक्षिविद्वान्न उपावसृजत्मन्या समञ्जन् देवानां पाथ अरेतुथा हवेगुंखे वनस्पतिः शमिता देव अग्निः स्वदन्तु हव्यं मधुना घृतेन सद्यो जातो व्यमिमीत जज्ञमग्निर्देवानामभवत् पुरोगाः अस्य होतुः परदिश्रेतस्य वाचि स्वाहा कृतज्ञं हविरदन्तु देवाः केतुं कृण्वन्न केतवे पेशो मर्जा अपेशसे समुखद्भिरजायथाः जीमूतस्येव भवति प्रतीकं जद्वर्मे जातिसमदामुपस्थे अनाविद्धया तन्वा जयतवग्गुं सत्वा वर्मणो महिमा पिबर्तु धन्वनागा धन्वना जिञ्जयेम धन्वना तीव्राः समदो जयेम धनुः शत्रोरपकामं कृणोति धन्वना सर्वाः परदिशो जयेम। वक्ष्यन्ति वेदागनिगन्ति कर्णं प्रियगुं सखायं परिखसवजाना जोखे वशिङ्क्ते वितताधिधन्वन्त्या इयगुं समने पारयन्ति। ते आचरन्ति समने वजोखा मातेव पुतरं बिभ्रतामुपस्थे अपशत्रोन्विधीयता गुंसंविधाने आर्तने इमे विस्फुरन्ते अमितरान्न बह्वीनां पिता बहुरस्य पुतरश्चिश्चा कृणोतु समनावगत्य इखुधिः शङ्काः प्रेतनाश्च सर्वाः पृष्ठे निनद्ध जयति परसूतः रथे तिष्ठन्नयति वाजिनः पुरोजतर यतर कामयते सुखारथिः अभीषूणां महिमानं पनायतमनः पश्चादनु यच्छन्ति रसमयः। तीव्रान् घोखान् कृण्वते वृखपाणयोश्वारथेभिः सह वाजयन्तः अवक्रामन्तः प्रपदैरमितरान् क्षीणन्ति शतरूरनपव्ययन्तः रथवाहनगुं हविरस्य नाम जतरा योधन्निहितमस्य वर्म ततरारथमुपशगमगुं सदेम विषवाः वयगुं सुमनस्य मानाः स्वादुःखगुं सदः पितरो वयोधाः कृच्छ्रेश्रितः शक्तिवन्तो गभीराः चित्रसेना इखुबला अमृध्राः सतो वीरा उरवो व्रातसाहाः ब्राह्मणा सह पितरः सौम्या सह शिवेनोद्यावा पृथिवी अनेहसा ऊखानः पातु दुरिताधृता वृधो रक्षामाकीर्णो अघशगुं स ईशत सुपर्णं वस्ते मृगो अस्यादन्तो गोभिः सन्नद्धा पतति परसूता जतरा नरः सञ्चव्येतद्रवन्ति ततरास्मभ्यमिखवः शर्म जग्गुं सन्न रजिते परिवृङ्धिनोष्मा भवतु नस्तनोः सोमो अधिब्रवीतु नो दितिः शर्म जच्छतु आजङ्घन्ति सान्वेखाञ्जघना उपजिघ्नते अश्वाजनिपरचेतसोऽश्वान्समत्सुचोदय अहिरिव भोगैः पर्जयति बाहुञ्जाय हेतिं परिबाधमानः हस्तघ्नो विषवावयुनान् विद्वान् पुमान् पुमा गुंसं परिपातु विश्वतः वनस्पते वीड्वङ्गो हि भूया असमत्सखा परतरणः सुवीरः गोभिः सन्नद्धो असि पीडयसवास्थाताते जयतु जेतवानि दिवः पृथिव्याः पर्जोज उद्भृतं। वनस्पतिभ्यः प्रजाभृतगुंसहः अपामोज्मानं परिगोभिरा व्रतमिन्द्रस्य वज्रगुं हविखारथञ्जज इन्द्रस्य वज्रो मरुतामनीकं मित्रस्य गर्भो वरुणस्य नाभिः सेमान्नो हव्यदातिञ्जुखाणो देवरथप्रतिहव्यागृभाय उपश्वासय पृथिवीमुदद्यां पुरुतराते मनुतां विष्ठितं जगत सदुन्दुभे सजोरिन्द्रेण देवैर्दूराद्दवीय अपसेधशत्रून्न आक्रन्दय बलमोजो न आधा निष्टनिः दुरिता बाधमानः अपप्रोथदुन्दुभेदुच्छुना इत इन्द्रस्य मुष्टिरसि पीडयस्व आमोरजप्रत्यावर्तयेमाः केतुमद्दुन्दुभिर्वावदेते समश्वपर्णाश्चरन्ति नो नरोऽस्मा कमिन्द्ररथिनो जयन्तु आग्नेयः कृष्णग्रीवः सारस्वती मेखे बभ्रुः सौम्यः पौषणः श्यामः शितिपृष्ठो बार्हस्पत्यः शिल्पो वैशवदेव ऐन्द्र ऋणो मारुतः कल्माख ऐन्द्रागणः सगुंहितो रामः सावितरो वारुणः कृष्ण एकशीतिपातपेतवः अग्नयेनेकवते रोहिताञ्जिरनड्वा नथो रामौ सावितरौ पौषणौ रजतनाभिवैशवदेवौ पिशङ्गौ तु परौ मारुतः कल्माख आग्नेयः कृष्णो जहासारसवती मेघे वारुणः पेतवः अग्नये गायत्रायत्रिव्रतेराथन्तरायाष्टाकपाल इन्द्र यत्रैष्टुभाय पञ्चदशाय बार्हतायैका दशकपालो विश्वेभ्यो देवेभ्यो जागतेभ्यः सप्तदशेभ्यो वैरूपेभ्यो द्वादशकपालो मित्रावरुणाभ्या मानुष्टुभाभ्यामेकविग्गुं शाभ्यां वैराजाभ्यां पयस्या बृहस्पतये पाङ्क्तायत्रिणवा यशाक्वराय चरुः सवितर औष्णिः यत्रयस्त्रिग्गुं शायरैवता यद्वादशकपालः पराजापत्यश्चरुरदित्यै विष्णुपत्न्यै चरुरग्नये वैश्वानराय द्वादशकपालो नुमत्या अष्टाकपालः। हरिः ॐ मा।